नमो नमः सर्वेभ्यः। कथम् अस्ति भवान् सर्वे? आशा अस्ति भवान् कुशलाः सन्ति। अहमपि कुशलिनी अस्मि। केस्पि क्रियेशन् प्रस्तुत अन्य एकचित् संस्कृत कथाः शान्तचित्ततायाः मार्गः। गजाननः लिखित अस्ति शान्तचित्ततायाः मार्गः। ध्यानेन शृण्वन्तु सर्वेभ्यः। कश्चन शिष्यः सर्वदा मनसः बहुधा प्रयत्नं कृत्वा अपि सः मनसः शान्ततायाः सम्पादने साफल्यं न प्राप्नोत्। कदाचित् सः स्वसमस्यां गुरुं निवेदितवान्। तदा गुरुः काचित् कथां श्रावितवान्। कथाम् अस्ति कदाचित् कश्चन गजः वृक्षस्य पर्णानां खादने मग्नः आसीत्। तदवसरे कश्चन भृङ्गः आगत्य गजस्य कर्णयोः समीपे शब्दम् अकरोत्। गजः तु तद्विषये अवधानवान् न आसीत्। भृङ्गः तस्य कर्णे परितः भ्रमणं बहुधा शब्दम् उदपादयत्। तथापि गजः तु शान्ततया पर्णखादने मग्नः आसीत्। अन्ते श्रान्तः भृङ्गः गजस्य कर्णस्य उपरि उपविश्य अपृच्छत्, भोः गजराज, किं भवान् बधिरः? मया क्रियमाणः शब्दः कि भवता न श्रुतः? नाहं बधिरः, तव शब्दः मया श्रुतः एव। मम कश्चन प्रश्नः, किमर्थं भवान् सर्वदा चञ्चलः एव भवति? गजः अपृच्छत्। तदा भृङ्गेन उक्तं, मया द्रष्टुं श्रुतुम् इत्यादिकं सर्वे मां प्रभावयति। अतः मनसि सर्वदा विचारतः रङ्गः। तस्मात् क्षणं यावत् अपि अहं शान्ततया स्थातुं न शक्नोमि। तस्मात् एवं मम व्यवहारे चाञ्चल्यं। तदस्तु भवान् तु सर्वदा शान्तचित्तः एव भवति, तथा कथम् इति। मया अपि विविधैः इन्द्रियैः विविधा विषयाः गृह्यन्ते एव। तथापि तानि इन्द्रियाणि मयि प्रभावं न जनयन्ति, यतः मम मनः सर्वदा निगृहितं भवति। यत् कार्यं करोमि तत्र अहं पूर्णेन मनसा प्रवृत्तिं दर्शयामि। तदवसरे अन्ये विषयाः मम मनः प्रभावितुं न अर्हन्ति, गजेन उक्तम्। कथाश्रावणं समाप्य गुरुः अवदत्, अस्मान् परितः यद्युत् प्रवर्ते तत्र, किन्तु ते अंशाः अस्माकं मनसि चाञ्चल्यं न जनयेयुः। यत् क्रियते तत्र मनसः पूर्णमग्नतः स्यात्। अस्माकं निर्णयः बाह्याशप्रभावयुक्तः न भवेत्। अयमेव शान्तचित्ततया मार्गः इति। यदि भवद्भ्यः एतत् वीडियो रोचते तर्हि लाइक बटन मारयितुं न विस्मरन्तु, तथा च मम चैनलं सब्सक्राइबं कुर्वन्तु न विस्मरन्तु। धन्यवादः। पुनर्मिलामः।